ॐ श्री गणेशाय नमः। आदित्यहृदयम् ॐ अस्य श्री आदित्यहृदय स्तोत्रमन्त्रस्य श्री अगस्त्य ऋषिः अनुष्टुप् छन्दः श्री आदित्यहृदय भूतो भगवान् ब्रह्मा देवता। ॐ बीजं रश्मिमतेरिति शक्तिः। ॐ तत्सवितुरित्यादि गायत्री कीलकम् निरस्ताशेष विघ्नतया ब्रह्म विद्या सिद्धौ सर्वत्र जय सिद्धौ च विनियोगः। ॐ अगस्त्य ऋषये नमः शिरसे। ॐ अनुष्टुप् छन्दसे नमः मुखे। ॐ आदित्य हृदय भूत ब्रह्म देवतायै नमः हृदये। ॐ बीजाय नमः गुह्ये। ॐ रश्मिमते शक्तये नमः पादयोः। ॐ तत्सवितुरित्यादि गायत्री कीलकाय नमः नाभौ। ॐ करन्यासः। ॐ रश्मिमते अंगुष्ठाभ्यां नमः। ॐ समुद्धते तर्जनीभ्यां नमः। ॐ देवासुर नमस्कृताय मध्यमाभ्यां नमः। ॐ विवस्वते अनामिकाभ्यां नमः। ॐ भास्कराय कनिष्ठिकाभ्यां नमः। ॐ भुवनेश्वराय करतलकरपिष्टाभ्यां नमः हृदयादिन्यासः। ॐ रश्मिमते हृदयाय नमः। ॐ समुद्धते शीर्षे स्वाहा। ॐ देवासुर नमस्कृताय शिखायै वसट। ॐ विवस्वते कवचाय हुम्। ॐ भास्कराय नेत्राय वसट। ॐ भुवनेश्वराय अस्त्राय फट। अथादित्य हृदयम् ततो युद्ध परिश्रान्तां समरे चिन्तया स्थितां रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितां देवतैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपागम्य ब्रवीद् राम मगस्त्यो भगवान् ऋषिः। राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वान् नरीन् वत्स समरे विजयिष्यसि। आदित्य हृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यमक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विभस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्येषा तेजस्वी रश्मिभावनः। एष देवासुरगणा लोकान् पाति गभस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवा स्कन्धा प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो बसवा साध्या यस्विनौ मरुतो मनः वायुर्वह्निः प्रजा प्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगा पूका गभस्तिवान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो मतनः शम्भुः त्वष्टा मार्तण्ड अंशुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः
अग्निगर्भोदिते पुत्रः शङ्खं शिशिरनाशनः व्योमनाथस्तमो भेदे ऋग्यजुष्यामपारगः घनवृष्टिरपमित्रो विन्ध्यवीथिप्लङ्गमः आतपे पण्डली मृत्यो पिङ्गलः सर्वतापनः कविर्विश्वो महातेजः रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणां मदिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मा नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हर्षस्वाय नमो नमः नमो नमः सहस्रांश आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः ब्रह्मेशान्यच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमग्नाय शत्रुघ्नाय मितात्मने कृतघ्नाय देवाय ज्योतिषाम्पतये नमः तप्तचामीकराभाय वह्नये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ते भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणाम् वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृतानि लोकेषु सर्व एष रविप्रभो फलस्तुतिः एनमापत्सु कृच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसेदपि राघव पूजयसु वैनमेकाग्रो देवदेवं जगत्पते एतत्त्रिगुणितं जपत्वा युद्धेषु विजयिष्यसि एतत्त्रिगुणितं जपत्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एवमुक्त्वा तदागत्य जगाम च यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जपत्वा तु परमहर्षमवाप्तवान् त्रिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य दृष्ट्वात्मा युद्धाय समुपागतम् सर्वयत्नेन महता वधे तस्य धृतो भवात् अथ रविरदनिरीक्ष्य रामम् मुदितमनाः परमं प्रहृष्यमाणः निशिचरपतिसङ्क्षयं विदित्वा सुरगणमध्य गतो वचस्त्वरेति आदित्यद्वादशनामस्तोत्रम् एकचक्रो रथो यस्य दिव्यः कनकभूषणः समय भवतु सुप्रीतः पञ्चहस्तो दिवाकरः आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं
चतुर्थं तु प्रभाकरः पञ्चमं तु सहस्रांशुः षष्ठमं चैव त्रिलोचनः सप्तमं हरिदस्वश्च अष्टमं तु विभावसुः नवमं दिनकृतप्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातः काले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। ॐ श्रीगणेशाय नमः। आदित्यहृदयस्तोत्रम् ॐ अस्य श्रीमदादित्यकवचस्तोत्र महामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप् जगतिश्छन्दसि गृणीरिति बीजम् सूर्य इति शक्तिः आदित्य इति कीलकम् श्री सूर्यनारायण प्रीत्यर्थे जपे विनियोगः ध्यानम् उदयाचलमागत्य वेदरूपमनामयम् तुष्ट्वा परया भक्त्या वालखिल्यादिभिर्भृताम् देवासुरैः सदा वन्द्यम् ग्रहैश्च परिवेष्टिताम् ध्यायन् स्तुवन् पठन् नाम यस्य सूर्यकवचं सदा गृणे पातो शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातो श्रुतिः पातो प्रभाकरः घ्राणं पातो सदा भानुः अर्कं पातो मुखं तथा जिह्वां पातो जगन्नाथः कण्ठं पातो विभावसुः स्कन्धौ ग्रहपतिः पातो भुजौ पातो प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्तास्व नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु शृङ्खिणी उरु पातु सुरश्रेष्ठो जानूनि पातु भास्करः जङ्घे पातु च मार्तण्डो गलं पातु त्रिशाम्पतिः पादौ बृन्धः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते अयातयामं तं कश्चित् वेदरूपः प्रभाकरः स्तोत्रेणानेव सन्तुष्टो बालखिल्यादिभिर्भृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमं भुविः कृताञ्जले पुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयामविवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयम् शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकम् मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः
कृतकृत्यो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं या पठेत् शृणुयाद्वापि सर्वपापै प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात् एकचक्रो रथो यस्य दिव्यः कनकभूषणः समय भवतु सुप्रेतः पञ्चहस्तो दिवाकरः आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पञ्चमं तु सहस्रांशुः षष्ठमं चैव त्रिलोचनः सप्तमं हरिदस्वश्च अष्टमं तु विभावसुः नवमं दिनकृतोत् प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रैर्मूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यते आदित्यहृदयं नामावलिः ॐ रश्मिमते नमः ॐ समुद्धते नमः ॐ देवासुरनमस्कृताय नमः ॐ विवस्वतये नमः ॐ भास्कराय नमः ॐ भुवनेश्वराय नमः ॐ सर्वदेवात्मकाय नमः ॐ तेजस्विने नमः ॐ रश्मिभुवनाय नमः ॐ देवासुरगणलोकपालाय नमः ॐ ब्रह्मणे नमः ॐ विष्णवे नमः ॐ शिवाय नमः ॐ स्कन्धाय नमः ॐ प्रजापतये नमः ॐ महेन्द्राय नमः ॐ धनदाय नमः ॐ कालाय नमः ॐ यमाय नमः ॐ सोमाय नमः ॐ अपांपतये नमः ॐ पितृमूर्तये नमः ॐ वसुमूर्तये नमः ॐ साध्यमूर्तये नमः ॐ अश्विमूर्तये नमः ॐ मरुन्मूर्तये नमः ॐ मनवे नमः ॐ वायुमूर्तये नमः ॐ वह्नये नमः ॐ प्रजमूर्तये नमः ॐ प्राणाय नमः ॐ ऋतवे नमः ॐ कर्त्रे नमः ॐ प्रभाकराय नमः ॐ आदित्याय नमः ॐ सवित्रे नमः ॐ सूर्याय नमः ॐ खगाय नमः ॐ पूषणे नमः ॐ गभस्तिमते नमः ॐ सुवर्णसदृशाय नमः ॐ भानवे नमः ॐ हिरण्यरेतसे नमः ॐ दिवाकराय नमः ॐ हरिदस्वाय नमः ॐ सहस्रार्चिसे नमः ॐ सप्तसप्तये नमः ॐ मरीचिमते नमः ॐ तिमिरोन्मथनाय नमः ॐ संभवे नमः ॐ त्वष्ट्रे नमः ॐ मार्तण्डाय नमः ॐ अंशुमतये नमः ॐ हिरण्यगर्भाय नमः ॐ शिशिराय नमः ॐ तपनाय नमः ॐ भास्कराय नमः ॐ रवये नमः
ॐ अग्निगर्भाय नमः ॐ अदितेः पुत्राय नमः ॐ शङ्खाय नमः ॐ शिशिरनाशनाय नमः ॐ व्योमनाथाय नमः ॐ तमोभेदिने नमः ॐ ऋग्यजुः सामपारगाय नमः ॐ धनवृष्टये नमः ॐ अपामित्राय नमः ॐ विन्ध्यवीथिपल्लवगमनाय नमः ॐ आतपीने नमः ॐ मण्डलीने नमः ॐ मृत्यवे नमः ॐ पिङ्गलाय नमः ॐ सर्वतापनाय नमः ॐ कवये नमः ॐ विवस्मै नमः ॐ महातेजसे नमः ॐ रक्ताय नमः ॐ सर्वभवोद्भवाय नमः ॐ नक्षत्रग्रहताराणाम् अधिपाय नमः ॐ विश्वभावनाय नमः ॐ तेजसामपि तेजस्विने नमः ॐ द्वादशात्मने नमः ॐ इन्द्राय नमः ॐ धात्रे नमः ॐ भगाय नमः ॐ पूषणे नमः ॐ मित्राय नमः ॐ वरुणाय नमः ॐ अर्यमणे नमः ॐ अर्चिस्मते नमः ॐ विवस्वते नमः ॐ त्वष्ट्रे नमः ॐ सवित्रे नमः ॐ विष्णवे नमः पूर्वाय गिरये नमः ॐ पश्चिमायाद्रये नमः ॐ ज्योतिर्गणानां पतये नमः ॐ दीनाधिपतये नमः ॐ जयाय नमः ॐ जयभद्राय नमः ॐ हर्षस्वाय नमः ॐ सहस्रांशवे नमः ॐ आदित्याय नमः ॐ उग्राय नमः ॐ वीराय नमः ॐ सारंगाय नमः ॐ पद्मप्रबोधाय नमः ॐ प्रचण्डाय नमः ॐ ब्रह्मेशान्यच्युतेशाय नमः ॐ सूर्याय नमः ॐ आदित्यवर्चसे नमः ॐ भास्वते नमः ॐ सर्वभक्षाय नमः रौद्र्यवपुषे नमः ॐ तमोघ्नाय नमः ॐ हिमघ्नाय नमः ॐ शत्रुघ्नाय नमः ॐ अमितात्मने नमः ॐ कृतघ्नाय नमः ॐ देवाय नमः ॐ ज्योतिषां पतये नमः ॐ तप्तचामीकराभ्यां नमः ॐ वहनये नमः ॐ विश्वकर्मणे नमः ॐ तमोविघ्नाय नमः ॐ घृणये नमः ॐ लोकसाक्षिणे नमः ॐ भूतेष्ट्रे नमः ॐ भूतपालाय नमः ॐ भूतनाशाय नमः ॐ पायते नमः ॐ तपते नमः ॐ वर्षते नमः ॐ सुप्तेषु जाग्रते नमः ॐ भूतेषु परिनिष्ठाय नमः ॐ अग्निहोत्राय नमः ॐ अग्निहोत्रीणां फलाय नमः ॐ परम समर्थाय परम ब्रह्मणे नमः ॐ श्री गणेशाय नमः आदित्य हृदयम् ॐ अस्य श्री आदित्य हृदय स्तोत्र मंत्रस्य श्री अगस्त्य ऋषिः अनुष्टुप् छन्दः श्री आदित्य हृदय भूतो भगवान् ब्रह्मा देवता ॐ बीजं रश्मिमतेरिति शक्तिः ॐ
तत्सवितुरित्यादि गायत्रे कीलकम् निरस्तासे सविघ्नतया ब्रह्म विद्या सिद्धौ सर्वत्र जय सिद्धौ च विनियोगः। ॐ अगस्तऋषये नमः शिरसे। ॐ अनुष्टुप् छन्दसे नमः मुखे। ॐ आदित्यहृदयभूत ब्रह्मदेवतायै नमः हृदये। ॐ बीजाय नमः गुह्ये। ॐ रश्मिमते शक्तये नमः पादयोः। ॐ तत्सवितुरित्यादि गायत्रे कीलकाय नमः नाभौ। ॐ करन्यासः। ॐ रश्मिमते अंगुष्ठाभ्यां नमः। ॐ समुद्धते तर्जनीभ्यां नमः। ॐ देवासुर नमस्कृताय मध्यमाभ्यां नमः। ॐ विवस्वते अनामिकाभ्यां नमः। ॐ भास्कराय कनिष्ठिकाभ्यां नमः। ॐ भुवनेश्वराय करतलकरपिष्टाभ्यां नमः हृदयादिन्यासः। ॐ रश्मिमते हृदयाय नमः। ॐ समुद्धते शीर्षे स्वाहा। ॐ देवासुर नमस्कृताय शिखायै वसट। ॐ विवस्वते कवचाय हुम्। ॐ भास्कराय नेत्राय वसट। ॐ भुवनेश्वराय अस्त्राय फट। अथादित्यहृदयम् ततो युद्धपरिश्रान्ताम् समरे चिन्तया स्थिताम् रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थिताम् देवतैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपागम्य ब्रवीद् राम मगस्त्यो भगवान् ऋषिः। राम राम महाबाहो शृणुगुह्यं सनातनम् येन सर्वान् नरीन् वत्स समरे विजयिष्यसि। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयावहं जपे नित्यमक्षयं परमं शिवम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनम् चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतम् पूजयस्व विभस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्येषा तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवा स्कन्धा प्रजापतिः महेन्द्रो धनदा कालो यमा सोमो ह्यपाम्पतिः पितरो बसवा साध्या यस्मिनौ मरुतो मनः वायुर्वनिः प्रजा प्राणा ऋतुकर्ता प्रभाकरः आदित्या सविता सूर्यः खगा पूका गभस्तिवान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वा सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो मतनः शम्भुः त्वष्टा मार्तण्ड अंशुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खं शिशिरनाशनः व्योमनाथस्तमो भेदे ऋग्यजुश्यामपारगः घनवृष्टिरपमित्रो विन्ध्यवीथिप्लङ्गमः आतपे पण्डली मृत्यो पिङ्गलः सर्वतापनः कविर्विश्वो महातेजः
रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणां मदिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मा नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हर्षस्वाय नमो नमः नमो नमः सहस्रांश आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः ब्रह्मेशान्यच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमग्नाय शत्रुघ्नाय मितात्मने कृतघ्नाय देवाय ज्योतिषाम्पतये नमः तप्तचामीकराभाय वह्नये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ते भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणाम् वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृतानि लोकेषु सर्व एष रविप्रभो फलस्तुतिः एनमापत्सु कृच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसेदपि राघव पूजयसु वैनमेकाग्रो देवदेवं जगत्पते एतत् त्रिगुणितं जपत्वा युद्धेषु विजयिष्यसि एतत् त्रिगुणितं जपत्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं तं वधिष्यसि एवमुक्त्वा तदागत्य जगाम च यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जपत्वा तु परमहर्षमवाप्तवान् त्रिराचम्या शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य दृष्ट्वात्मा युद्धाय समुपागतम् सर्वयत्नेन महता वधे तस्य धृतो भवात् अथ रविरदनिरीक्ष्य रामम् मुदितमनाः परमं प्रहृष्यमाणः निशिचरपतिसङ्क्षयं विदित्वा सुरगणमध्य गतो वचस्त्वरेति आदित्यद्वादश नाम स्तोत्रम् एकचक्रो रथो यस्य दिव्यः कनकभूषणः समय भवतु सुप्रीतः पञ्चहस्तो दिवाकरः आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पञ्चमं तु सहस्रांशुः षष्ठमं चैव त्रिलोचनः सप्तमं हरिदस्वश्च अष्टमं तु विभावसुः नवमं दिनकृत प्रोक्तं
दशमं द्वादशात्मकः एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातः काले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। ॐ श्रीगणेशाय नमः। आदित्यहृदयस्तोत्रम्। ॐ अस्य श्रीमदादित्यकवचस्तोत्र महामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप् जगतिश्छन्दसि गृणीरिति बीजम् सूर्य इति शक्तिः आदित्य इति कीलकम् श्री सूर्यनारायण प्रीत्यर्थे जपे विनियोगः ध्यानम् उदयाचलमागत्य वेदरूपमनामयम् तुष्ट्वा परया भक्त्या वालखिल्यादिभिर्वृतम् देवासुरैः सदा वन्द्यम् ग्रहैश्च परिवेष्टितम् ध्यायन् स्तुवन् पठन् नाम यस्य सूर्यकवचं सदा गृणे पातो शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातो श्रुतिः पातो प्रभाकरः घ्राणं पातो सदा भानुः अर्कं पातो मुखं तथा जिह्वां पातो जगन्नाथः कण्ठं पातो विभावसुः स्कन्धौ ग्रहपतिः पातो भुजौ पातो प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्तास्व नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु शृङ्खिणी उरु पातु सुरश्रेष्ठो जानूने पातु भास्करः जङ्घे पातु च मार्तण्डो गलं पातु त्रिसम्पतिः पादौ बृन्धः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते अयातयामं तं कश्चित् वेदरूपः प्रभाकरः स्तोत्रेणानेव सन्तुष्टो बालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमं भुविः कृताञ्जले पुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयामविवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयम् शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकम् मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं
पवित्रं पापनाशनं या पठेत् शृणुयाद्वापि सर्वपापै प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात् एकचक्रो रथो यस्य दिव्यः कनकभूषणः समय भवतु सुप्रेतः पञ्चहस्तो दिवाकरः आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पञ्चमं तु सहस्रांशुः षष्ठमं चैव त्रिलोचनः सप्तमं हरिदस्वश्च अष्टमं तु विभावसुः नवम दिनकृतोत् प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रैर्मूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यते आदित्यहृदयं नामावलिः ॐ रश्मिमते नमः ॐ समुद्धते नमः ॐ देवासुरनमस्कृताय नमः ॐ विवस्वतये नमः ॐ भास्कराय नमः ॐ भुवनेश्वराय नमः ॐ सर्वदेवात्मकाय नमः ॐ तेजस्विने नमः ॐ रश्मिभुवनाय नमः ॐ देवासुरगणलोकपालाय नमः ॐ ब्रह्मणे नमः ॐ विष्णवे नमः ॐ शिवाय नमः ॐ स्कन्धाय नमः ॐ प्रजापतये नमः ॐ महेन्द्राय नमः ॐ धनदाय नमः ॐ कालाय नमः ॐ यमाय नमः ॐ सोमाय नमः ॐ अपांपतये नमः ॐ पितृमूर्तये नमः ॐ वसुमूर्तये नमः ॐ साध्यमूर्तये नमः ॐ अश्विमूर्तये नमः ॐ मरुन्मूर्तये नमः ॐ मनवे नमः ॐ वायुमूर्तये नमः ॐ वह्नये नमः ॐ प्रजमूर्तये नमः ॐ प्राणाय नमः ॐ ऋतवे नमः ॐ कर्त्रे नमः ॐ प्रभाकराय नमः ॐ आदित्याय नमः ॐ सवित्रे नमः ॐ सूर्याय नमः ॐ खगाय नमः ॐ पूषणे नमः ॐ गभस्तिमते नमः ॐ सुवर्णसदृशाय नमः ॐ भानवे नमः ॐ हिरण्यरेतसे नमः ॐ दिवाकराय नमः ॐ हरिदस्वाय नमः ॐ सहस्रार्चिसे नमः ॐ सप्तसप्तये नमः ॐ मरीचिमते नमः ॐ तिमिरोन्मथनाय नमः ॐ संभवे नमः ॐ त्वष्ट्रे नमः ॐ मार्तण्डाय नमः ॐ अंशुमतये नमः ॐ हिरण्यगर्भाय नमः ॐ शिशिराय नमः ॐ तपनाय नमः ॐ भास्कराय नमः ॐ रवये नमः ॐ अग्निगर्भाय नमः ॐ अदितेः पुत्राय नमः ॐ शङ्खाय नमः ॐ शिशिरनाशनाय नमः ॐ व्योमनाथाय नमः
ॐ तमोभेदिने नमः ॐ ऋग्यजुः सामपारगाय नमः ॐ धनवृष्टये नमः ॐ अपां मित्राय नमः ॐ विन्ध्यवीथिपल्लवगमनाय नमः ॐ आतपीने नमः ॐ मण्डलीने नमः ॐ मृत्यवे नमः ॐ पिङ्गलाय नमः ॐ सर्वतापनाय नमः ॐ कवये नमः ॐ विवस्मै नमः ॐ महातेजसे नमः ॐ रक्ताय नमः ॐ सर्वभवोद्भवाय नमः ॐ नक्षत्रग्रहताराणाम् अधिपाय नमः ॐ विश्वभावनाय नमः ॐ तेजसामपि तेजस्विने नमः ॐ द्वादशात्मने नमः ॐ इन्द्राय नमः ॐ धात्रे नमः ॐ भगाय नमः ॐ पूषणे नमः ॐ मित्राय नमः ॐ वरुणाय नमः ॐ अर्यमणे नमः ॐ अर्चिस्मते नमः ॐ विवस्वते नमः ॐ त्वष्ट्रे नमः ॐ सवित्रे नमः ॐ विष्णवे नमः पूर्वाय गिरये नमः ॐ पश्चिमायाद्रये नमः ॐ ज्योतिर्गणानां पतये नमः ॐ दीनाधिपतये नमः ॐ जयाय नमः ॐ जयभद्राय नमः ॐ हर्षस्वाय नमः ॐ सहस्रांशवे नमः ॐ आदित्याय नमः ॐ उग्राय नमः ॐ वीराय नमः ॐ सारंगाय नमः ॐ पद्मप्रबोधाय नमः ॐ प्रचण्डाय नमः ॐ ब्रह्मेशान्यच्युतेशाय नमः ॐ सूर्याय नमः ॐ आदित्यवर्चसे नमः ॐ भास्वते नमः ॐ सर्वभक्षाय नमः रौद्र्यवपुषे नमः ॐ तमोघ्नाय नमः ॐ हिमघ्नाय नमः ॐ शत्रुघ्नाय नमः ॐ अमितात्मने नमः ॐ कृतघ्नाय नमः ॐ देवाय नमः ॐ ज्योतिषां पतये नमः ॐ तप्तचामीकराभ्यां नमः ॐ वहनये नमः ॐ विश्वकर्मणे नमः ॐ तमोविघ्नाय नमः ॐ घृणये नमः ॐ लोकसाक्षिणे नमः ॐ भूतेष्ट्रे नमः ॐ भूतपालाय नमः ॐ भूतनाशाय नमः ॐ पायते नमः ॐ तपते नमः ॐ वर्षते नमः ॐ सुप्तेषु जाग्रते नमः ॐ भूतेषु परिनिष्ठाय नमः ॐ अग्निहोत्राय नमः ॐ अग्निहोत्रीणां फलाय नमः ॐ परम समर्थाय परम ब्रह्मणे नमः।